हरे कृष्णा। अद्य वयं स्वराः कथं पठनीयम् इति ज्ञास्यामः। अ आ इ ई उ ऊ ऋ ऋ ल ए ऐ ओ औ अम् अः। पुनरेकवारं वदिष्यामि। अ आ इ ई उ ऊ ऋ ऋ ल ए ऐ ओ औ अम् अः। अतः अर्जुनः। आतः आम्रम्। ईतः इतिहासः। ईतः ईश्वरः। उत उतः उरगः। ऊतः ऊर्ध्वम्। ऋतः ऋषिः। ऋतः ऋ। लतः क्लृप्तम्। एतः एकम्। ऐतः ऐरावतः। ओतः ओजः। औतः औषधम्। औषधम्। अन्तः अंशः। विसर्गस्य कृते कृष्णः इति उदाहरणम्। कृष्णः। श्रीकृष्णार्पणमस्तु। धन्यवादः।